thank you and hey. it's

ഓ നമോ ഭഗവതേവരാമേനൃത്യം ശങ്കരേ ചർമാദേ

गुरुब्रह्म गुरुविष्णुः गुरुर्देव महेश्वराः गुरुर्साक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः गुरवेः सर्वलोकानाम् विषये निदायै सर्वविद्यानाम् श्रीदक्षिणामूर्तये नमः

ओम अपोज्य देवाय ओम ब्रह्मब्रह्मवः स्वरा अमापाता समस्ताद्रि दक्षिद्द्वार श्रीपरमेश्वरा भृत्यन्तम् सभाध्यान सर्वे शोभानि मुहूर्ते अध्यब्रह्मनाद्यप्रादेशे तत्रादले देवसनामन मन्त्रेखिल्य तथा पादेषु पृथ्वीभे भारतवर्षे भरतखंडे तथा कारणे गोदावरीयाः दक्षिणे तीरे शाली वाहनादके बौद्धअवतारे चेरावक्षेत्रे अस्मिन् वक्तारेव हारिके

अक्षयन्द्रिकस्य तो अमावासस्य दिव्यारायणपूजां करिष्ये शुभनक्षत्राशमयोगादिवदरणे मुणा विशेषे नविजिष्टायामिषपदतः विशे अमौखत्ता समस्तदुरितक्षेत्रद्वार श्रीपरमेश्वराप्रियज्यतमस्यस्य श्री जवारस्य श्री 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 नरेंद्र दामोदास्मोदिनामस्यस्य अभिष नमस्य योगी आदित्यनाथ जय नमस्य श्री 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 कृष्ण शास्त्री जय नमस्य अखंड हिंदू साम्राज्य स्थापनस्य गंडा हिंदू परंपरस्य सर्वा सनातना परंपरस्य सर्वा जीवराशि वर्गस्य सर्वा लोका सर्वा भक्ता श्री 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 सांबा सदा श्री श्री स्वामी देवता प्रिय दिव्या अक्षत दीगास्य मास गोजाम करिष्ये तदंगत्वेन कलशाराधनं करिष्ये कलशं गंधाक्षतरत्र पुष्पैरभ्यश्च कलशं पृष्ट्वा परजस्ये मुखे विष्णुः कण्ठे रुद्रा समश्रिताः मूले तत्रस्ति तव ब्रह्मा मध्ये सर्वे सप्तदीपावसुन्दरः ऋग्वेतो सामवेदो यतर्मणः अङ्गै च सर्वे सतुते कलाशम्भुसमश्रिताः अत्र गायत्री सावित्रि तथा तत अयन्ते पूजार्थम् दुरितक्षेकारकाः सर्वे समुद्रा सरिता तीर्ता निलदानदाः गङ्गे चायमुने चैवा गोदावरी सरस्वती नर्मदे सिन्धुकावेरि जलेऽस्मिन् सन्निधिं कुरु

सरदा परश्निया सिग्निया मरद्रत वेदस्तया जीकीय शुनक्या शोमया अस्तित्वरिंगाज सर्वतिप्तमावा हयामिस्ता मयामि पूजयामि तलशोद केना पूजा द्रव्यानि संप्रोक्ष्या देवम् संप्रोक्ष्या आत्मरंजा संप्रोक्ष्या शेषम् जलम् शिजा परिशा पूजाम् समर्पयामि

ಎಲ್ಲರೂ ಜೋರಾಗಿ ಹೇಳಿ ಓಂ ನಮಃ ಶಿವಾಯ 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 ಜೋರಾಗಿ ಹೇಳಿ ಮಮ ಮಮ कुट कुम क्षेम क्षेम स्थर्य विजय विजया वीर वीर अभय अभय आयु आयु आरोग्य आरोग्य ऐश्वरिया सिद्ध्यथम सिद्ध्यम धर्म धर्म अर्थ अर्थ काम काम मोक्ष मोक्ष चतुर्विध चतुर्विध पुषाथ पुषाथ पुण्य फल पुण्यपल सिद्ध्यर्थम समस्ता ग्रहाचारा पीड़ा पीड़ा परिहारा परिहारा अर्थम अर्थम समस्ता समस्ता दुरी तोफा दुरी तोफा शांत्यर्थम शांत्यर्थम मनस्संकल्प मनस्संकल्प सिद्ध्यर्थम सिद्ध्यर्थम सर्वा सर्वा कार्य कार्य निर्विघ्नता निर्विघ्नता सिद्ध्यर्थम सिद्ध्यर्थम सर्वा सर्वा मृत्युदोष मृत्युदोष परिहार परिहार द्वारा द्वारा दीर्घ दीर्घ आयुर आरोग्य आयुर श्री सिद्ध्यंब सांभ सदाशिव सदाशिव स्वामी स्वामी संपूर्ण संपूर्ण अनुग्रह अनुग्रह सिद्ध्यंब सांभ सदाशिव सदाशिव स्वामी स्वामी प्रीति ीत्यर्थे प्रीत्यर्थे श्री श्री अमावास्य अमावासस्य विशेषतः विशेषतः आराधना आराधना पूजाञ्च पूजाञ्च करिष्ये हर्षे ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय

ഓം വിരുവാ ഓം ഗവർദ്ധിനം നിലലു വൈതാവം ശങ്കരായ നമ ഓം ശൂലമാണയമേനം വിഷ്ണു വല്ല टाक्षाय नमः ॐ कालकालाय नमः कृपाभिधय नमः ॐ भीमाय नमः श्रीमूर्तये ॐ सर्वज्ञाय नमः परमात्मने नमः सोमसूर्याग्निलोचनाय नमः वा नमः यज्ञमयाय नमः सोमाय नमः पञ्चवस्त्राय नमः सदा शिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः वृणानाथाय नमः प्रजापतये नमः हिरण्या नमः न नमः सुदृशाय नमः निरीशाय नमः अनगाय नमा भूषणाय नमः वर्गाय नमा गृधन्वने माप्रियाय नमः नमः पुरारातये नमः मृत्युञ्जयाय नमः संसद नमः न्यापिनेगुरुवे नमः व्योमकेशाय नारुविक्रमाय नमः रुद्राय नमः तानवे नुद्ध्याय नगम्भराय नै नमः य न वाजाय नमः वृढाय नेवाय नमः महादेवाय नमः अभ्याय नन्ता विघ्राय नमः दक्षत्वर हराय नेत्रापिदे वा वयक्ताय नमः सहस्राक्षाय न वा सहस्रापति नमः अनन्ताय न तारकाय नमः परमेश्वराय नै नमो नमः सदाशिवेश्वरस्वामिने न वा

ओम भोसवस्वर्ग सर्वे सर्वेंद्रं वर्ग्वा देवस्य देवहि हि यो योनः प्रजोधयात ओम स्वामि अमृतमस्तु अमृतो मस्तनादि स्वाहा ओम प्राणय स्वाहा पाण्य स्वाहा यनय स्वाहा नाराय स्वाहा समाने स्वाहा ब्रह्मणे स्वाहा वेद्यं निवेदयामि मध्यह्यं बालयं समर्पयामि तथा दक्षिणान् समर्पयामि बालयं समर्पयामि पुनरार्जवनम समर्पयामि सर्वं उदकं दुत्वा भोगीस्थम्पयामिवर्णापुष्पम् समर्पयामि सर्वा पूजार्थे अक्षताम् समर्पयामि ओम्ेवदेवोत्तमा देवता सारभोमखिलाण्डकोटिब्रह्माण्डनायका ऋषिगणवन्द्या पुराणा पुरुष श्री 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 साम्बा सदा शिवेश्वर स्वयोपराग वेदोत्तमहामङ्गला नीराजनम् thank you सदा वसन्ताम् ऋरयारबिन्दे भवम् भवानी सहिताम् नमामि भवम् भवानी सहिताम् नमामि भवम् भवानी सहिताम् नमामि ओ यदा यदाय धर्मस्य प्लानिर्भवति भारत अभ्यस्ता अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय सह विनाशाय च दुष्कृता धर्म सम्भवामि युगे युगे हर नमः हर हर महमे